समस्तपापखण्डनं वीरभद्रं लिङ्गपुराणान्तर्गतवीरभद्रस्तुति। वीरभद्रो महातेजा हिमकुन्देन्दुसन्निभः रुद्रस्य तनयो रौद्रः शूलाशक्तमहाकरः सहस्रबाहुः सर्वज्ञ सर्वायुधद्धर स्वयं त्रेताग्निनयनो देव स्त्रैलोक्याभयदप्रभुः मातॄणां रक्षको नित्यं महावृषभवाहनः त्रैलोक्यन्नमितः श्रीमान् शिवपादार्चने रतः यज्ञस्य च शिरच्छेत्ता पूष्णो दन्तविनाशनः वह्नेर्हस्तहरः साक्षात् भगन्नेत्रनिपातनः पादाङ्गुष्ठेन सोमाङ्गपेशकः प्रभुसंज्ञकः उपेन्द्रेन्द्रयमादीनां देवानामङ्गतक्षकः सर्वस्वत्या महादेव्या नासिकोष्ठावकर्तनः गणेश्वरो यः सेनानी समे पापं व्यपोहतः। ॐ वीरभद्राय नमः।